इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्त्रेस्तो विष्णोः स्यूरसि विष्णोर्ध्रुवोस् वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता धातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् अधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम् ॐ शिवो नाम सुस्वाधितिस्ते पिता नामस्ते अस्तु मामाहि गुंसेः निवर्तयाम्यायुके नाद्याय प्रजननाय राय स्पोखाय सुप्रजास्तव यसुभिर् ॐ विश्वानि देव सवितुर्दुरितानि पराशुभचिद्भद्रं तन्न आशुभ द्यौः शान्तिरन्तरिक्ष गुं शान्तिः पृथिवी शान्तिराप शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्व शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वै एकवेदानागुंरसोजत्सामा सर्वेखामेवैनामेतद्वेदानागुंरसेनाभिकिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु।